वयं संस्कृतस्य कृते किमपि किं न करवाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम वयं संस्कृतस्य कृते भूमिरियं भारती जन्मदायिनी जननी भूमिरियं भारती जन्मदायिनी जननी संस्कृतिरपि संस्कृतं चतस्रो हि मातरः भूमिरियं भारती जन्मदायिनी जननी संस्कृतिरपि संस्कृतं चतस्रो हि मातरः भारतीय साहिती सनातनी सदातनी भारतीय साहिती सनातनी सदातनी वयमासां प्रसारकाः संस्कृतस्य माध्यमतः वयमासां प्रसारकाः संस्कृतस्य माध्यमतः वयं संस्कृतस्य कृते किमपि किं न करवाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम श्रवणं संभाषणं संस्कृते निरन्तरं श्रवणं संभाषणं संस्कृते निरन्तरं छात्रैः सह मित्रैः सह सर्वैः सह सर्वदापि श्रवणं संभाषणं संस्कृते निरन्तरं छात्रैः सह मित्रैः सह सर्वैः सह सर्वदापि स्वाध्यायः सद्रचनं सत्कवित्वमपि मननं स्वाध्यायः सद्रचनं सत्कवित्वमपि मननं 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 संस्कृत इति निःश्रेणिं समारुह्य विलसाम संस्कृते इति निःश्रेणिं समारुह्य विलसाम वयं संस्कृतस्य कृते किमपि किं न करवाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम संस्कृतमित्राणि वयं संस्कृतभवनानि वयं संस्कृतमित्राणि वयं संस्कृतभवनानि वयं वयं संस्कृतग्रामाः वयं संस्कृतग्रामाः संस्कृतनगराणि वयं संस्कृतमित्राणि वयं संस्कृतभवनानि वयं वयं संस्कृतग्रामाः संस्कृतनगराणि वयं संस्कृतकोशा वयं संस्कृतकोशा वयं संस्कृतवेशा वयं संस्कृतकोशा वयं संस्कृतवेशा वयं संस्कृतभूषा वयं संस्कृतभूषा वयं संस्कृतवाङ्मया वयं संस्कृतभूषा वयं संस्कृतवाङ्मया वयं वयं संस्कृतस्य कृते किमपि किं न करवाम स्वयं संघटितशक्त्या सिद्धिमत्र रचयाम स्वयं संघटितशक्त्या
सिद्धिमत्र रचयामा। चरत् संस्कृता वयं स्फुरत् संस्कृता वयं, चरत् संस्कृता वयं स्फुरत् संस्कृता वयं, वदत् संस्कृता वयं नदत् संस्कृता वयं, वदत् संस्कृता वयं नदत् संस्कृता वयं, चरत् संस्कृता वयं स्फुरत् संस्कृता वयं, वदत् संस्कृता वयं नदत् संस्कृता वयं, लसत् संस्कृता वयं लसत् संस्कृता वयं, हसत् संस्कृता वयं, लसत् संस्कृता वयं, हसत् संस्कृता वयं, नयत् संस्कृता वयं, नयत् संस्कृता वयं, जयत् संस्कृता वयं, जयत् संस्कृता वयं। जयतु संस्कृतं जयतु भारतं, जयतु संस्कृतं जयतु भारतं, नयत् संस्कृता वयं, जयत् संस्कृता वयं। वयं संस्कृतस्य कृते किमपि किं न करवाम, स्वयं संघटितशक्त्या सिद्धिमत्र रचयामा। वयं संस्कृतस्य कृते किमपि किं न करवाम, वयं संस्कृतस्य कृते किमपि किमपि करवाम, किमपि किमपि करवाम, किमपि किमपि करवाम।